चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणि शान्ते जय श्रीललिते रमे जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मि महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम् दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणि शान्ते जय श्रीललिते रमे जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्जपादपङ्कजशोभिते अणोरणुतरे लक्ष्मि महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदा ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदा ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहनादिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। ध्यानं चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवधात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्टा त्वां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्णुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। श्रीदेवाः उवाच। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्रीविजये देवीश्वरि श्रीदे जयर्धिधे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मि महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कुटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छास्वा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसनाते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृस्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं।